रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 यतेजं गिरिचलन्करं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेदं रं रं राक्षसान्तं सकलदिशयशं रामदूतं नमामि घं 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 खड्गहस्तं विशित्वरहरणं वेदाङ्गदीपं घं घं खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाशहं खं खं कल्पवृक्षं मणिमयमकुटं माया स्वरूपहं खं खं कालचक्रं सकलदिशयशं रामदूतं नमामि इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् सिद्धयोगं नकजनसदयम् आर्यपूजार्चिताङ्गम् सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् चित्स्वरूपं सकलदिशयशं रामदूतं नमामि साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सावधानं सकलदिशयशं रामदूतं नमामि द्वितीयाजनयस्तोत्रं समाप्तं सूक्ष्मावतारम् अन्तरात्मं रविश्रिनयनं रम्यगम्भीरभीमम् हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमङ्कराल